प्रियप्रेक्षकाः अत्र दिग्रहयोगः एव वयं चर्चां कुर्मः। अत्र दिग्रहयोगे अद्य भवत्पुरतः कुजमन्दयोः दिग्रहयोगः अस्य शुभाशुभफलनिरूपणं च अहं करोमि। प्रकरणम् इत्थं भवति। दुःखार्तो सत्यसन्धः स सवितृतनये भूमिजे निन्दितश्च। अत्र कुजमन्दयोगे दिग्रहयोगे नरः कीदृशः भवति? सः दुःखार्थः भवन्ति। सः दुःखार्थः भवति। दुःखार्थो सत्यसन्धः अस्य पदच्छेदः दुःखार्थः असत्यसन्धः इति भवति। सः दुःखार्थः भवति, सः असत्यसन्धः भवति इत्यर्थः। सः सवितृतनये, सविता सूर्यः, सवितुः तनयः सवितृतनयः, स सवितृतनये शनिना सह युक्तः कुजः कीदृशं नरं जनयति? अहं पूर्वं सूचितवान्। दुःखार्थः असत्यसन्धः च सः भवति। भूमिजे, भूमिजः कुजः, कुजेन सह निन्दितः च भवति। एषः योगः सुयोगः न भवति, दुर्योगः एव। अत्र कुज शनियोगे ज्योतिषशास्त्रे सौरार्ययोगः इति नामः अपि अस्ति। सौरार्ययोगः, सौरः इत्यस्य शनिः सूर्यपुत्रः, आरः इत्यस्य वक्रः कुजः। सः दुःखार्थः भवति, सः दुःखेन आर्तः पीडितः भवति इत्यर्थः। सः असत्यसन्धः भवति, न सत्यसन्धः असत्यसन्धः। सः सत्यसन्धः न भवति। सत्ये सन्धः सत्यसन्धः, न सत्यसन्धः असत्यसन्धः भवति। सः अपरमार्थप्रतिज्ञः भवति इत्यर्थः। सः निन्दितश्च भवति, सः कुल्सितः भवति इत्यर्थः। अत्र अस्मिन् योगे शुभफलस्य अनुभवं न द्रष्टुं शक्यते। अहं पूर्वं सूचितवान् सौरार्ययोगः, दिग्रहयोगे सौरार्ययोगः अत्र आनुकूल्यं न ददाति। धन्यवादः।